श्रीमद् रामायणे सुन्दरकाण्डे 40 सर्गः। श्रुत्वा तु वचनं तस्य वायुसूनोर्महात्मनः उवाचात्महितं वाक्यं सीतासुरसुतोपमा। त्वां दृष्ट्वा प्रियवक्तारं सम्प्रहृष्यामि वानर। अद्दसञ्जातसस्येव पृष्टिं प्राप्य वसुन्धरा। यथा तं पुरुषव्याघ्रं गात्रै शोकाभिकर्षितैः संस्पृशेयं सखामाहं तथा कुरु दयामयी। अभिज्ञानं च रामस्य दत्त्या हरिगणोत्तम क्षिप्तामीक्षिकां काकस्य कोपात् एकाक्षिसाधनीं। मनःशिलायास्तिलको गण्डपार्श्वे निवेशितः त्वया प्रणष्टे तिलके तं किल स्मर्तुमर्हसि। सवीर्यवान् कथं सीतां हृतां समनुमन्यसे। वसन्तीं रक्षसां मध्ये महेन्द्रवरुणोपमः। एष चूडामणिर्दिव्यो मया सुपरिरक्षितः। एतं दृष्ट्वा प्रहृष्यामि व्यसने त्वामिवानघ। एष निर्यादितः श्रीमान् मया ते वारिसम्भवः। अतः परं न शक्ष्यामि जीवितुं शोकलालसा। असह्यानि च दुःखानि वाचश्च हृदयच्छिदः। राक्षसीनां सुघोराणां त्वत्कृते मर्शयाम्यहं। धारयिष्यामि मासं तु जीवितं शत्रुसूदन। मासादूत्वं न जीविष्ये त्वया हीना नृपात्मज। घोरो राक्षसराजोऽयं दृष्टिश्च न सुखामयी। त्वां च श्रुत्वा विषज्जन्तं न जीवेयम् अहं क्षणं। वैदेह्यावचनं श्रुत्वा करुणं शाश्रुभाषितम् अदाब्रवीन्महातेजा हनुमान् मारुतात्मजः। तच्चोकविमुखो रामो देवी सद्येन ते शपे। रामे दुःखाभिभूते तु लक्ष्मणः परितप्यते। कथंचित् भवती दृष्टा न कालः परिशोचितुम्। इमं मुहूर्तं दुःखानाम् अन्तं द्रक्ष्यसि भामिनी। तावुभौ पुरुषव्याघ्रौ राजपुत्रावरिन्दमौ त्वद्दर्शनकृतोत्साहौ लङ्कां भस्मीकरिष्यतः। हत्वा तु समरे क्रूरं रावणं सगबान्धवं। राघवौ त्वां विशालाक्षि स्वां पुरीं प्रापयिष्यतः। यत्तु रामो विजानीयात् अभिज्ञानम् अनिन्दिते। प्रीतिसञ्जननं तस्य भूयस्त्वं दातुमर्हसि। सा ब्रवीदत्तमेवेति मयाभिज्ञानमुत्तमम्। एतदेव हि रामस्य दृष्ट्वा मत्केशभूषणं। श्रद्धेयं हनुमन्वाक्यं तव वीर भविष्यति। सथं मणिवरं गृह्य श्रीमान् प्लवगसत्तमः। प्रणम्य शिरसा देवीं गमनायोपचक्रमे। तमुत्पादकृतोत्साहम् अवेक्ष्य हरिपुङ्गवं वर्धमानं महावेगम् उवाच जनकात्मजा। अश्रुपूर्णमुखी दीना बाष्पगद्गदया गिरा। हनुमन् सिंहसङ्काशौ भ्रातरौ रामलक्ष्मणौ। सुग्रीवं च सहामात्यं सर्वान् ब्रूयाह्यनामयम्। यथा च स महाबाहुः मां तारयति राघवः। अस्मादुःखाम्बुसंरोधात् त्वं समादातुमर्हसि। इमं च तीव्रं मम शोकवेगं रक्षोभिरेभिः परिभत्सनं च
ब्रूयास्तु रामस्य कतः समीपं शिवश्चदेद्वास्तु हरिप्रवीर स राजपुत्र्या प्रतिवेदिदात्तः कविकृतात्तः परिहृष्टचेताः अल्पावशेषं प्रसमीक्ष्य कार्यं दिशं ह्युदीचीं मनसा जगाम। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 40 सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आंजनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।